Namaste, devotees. Today it is a very good day to destroy all sins. This day is known as Pradosh. The Pradosh coming on Thursdays is known as Guru Pradosh. On this powerful day, let's listen to Lord Krishna mantra. This mantra is very rare as well as powerful. This mantra is named as Sri Krishna Lahari mantra. This mantra gives enormous blessings of Lord Krishna and gives happy life. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Don't forget to listen to this mantra today in the morning as well as evening. Now, let's start the mantra. दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम्
प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम्
प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् दयां प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान्
दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितं प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान्
दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान्।